श्रीमद्भगवद्गीता अध्याय 15वा. ओम श्री परमात्मने नमः. अथ पंचदशोऽध्यायः. श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्. अर्धश्चोर्ध्वं प्रसुता तस्य शाखा गुणप्रविद्धा विषयप्रवाला. अर्धश्च मूल्याननसन्ततानि कर्मानुबन्धीनि मनुष्यलोके. न रूपमस्येह ततोपलभते नान्तो न चादिर्न च सम्प्रतिष्ठा. अश्वत्थमेन सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं परिमार्गितव्यं यस्मिन्नता न निवर्तन्ति भूय. तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणी. निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा. द्वन्द्वैर्यमुक्ता सुखदुःखसञ्जय गच्छन्त्यमूढा पदमव्ययन्त. न तद्भासयति सूर्यो न शशाङ्को न पावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मम. ममैवांशो जीवलोके जीवभूताः सनातन. मनः षष्ठानि इन्द्रियाणि प्रकृतिस्थान् कर्षति. शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीतैतानि संयाति वायुर्गन्धानि वाशयात्. श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति चानचक्षुषः. यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः. यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम्. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्. सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिर्ज्ञानमोहनं च. वेदैश्च सर्वैरहमेव वेदो वेदान्तकृद्वेदविदेव चाहम्. द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च. क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते. उत्तमः पुरुषस्त्वन्यः परात्मेत्युदारहतः यो लोकत्रयमाविश्य बिभर्त्यव्य ईश्वरः. यस्माक्षरमतीतोऽहं क्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः. यो मामेव समूढो जानाति पुरुषोत्तमः स सर्वविभजति मां सर्वभावेन भारत. इति गुह्यतं शास्त्रमिदमुक्तं मया नघ. एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृतस्य भारत. इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः. श्री सच्चिदानन्दार्पणमस्तु.